अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता। सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं। सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। सत्त्वं रजस्तम इति गुणा प्रकृति संभवा निबध्नन्ति महाबाहो देहि देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम्। सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। रजोरागात्मकं विद्धि तृष्णासंगसमुद्भवम्। तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनां। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदुत्तमविदां लोकान् मलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसंगिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं। रजसस्तु फलं दुःखं ज्ञानं तमसः फलं। सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा। जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा। नान्यं गुणेभ्यः कर्तारं यदा दृष्ट्वानुपश्यति। गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान्। जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु। किमाचारः कथं चैतां स्त्रीगुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव। न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति। उदासीनवदासीनो गुणैर्यो न विचाल्यते। गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते। समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो। सर्वारम्भपरित्यागी गुणातीतः स उच्यते। मां च यो व्यभिचारेण भक्ति योगेन सेवते
सगुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाः ममृतस्य व्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च। श्री पितृगायत्री मंत्र। पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात्। पितृदेवतायै नमः। ओम देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः। श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धो पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टम जन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रांग बीजं नमः शक्तिः स्वाहा कीलकं राहु कृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे तर्घशरीरवान्। नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम। जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरु मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः।
सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। श्रीकेतुकवचम्। ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदुत्तमविदां लोकान् मलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं। रजसस्तु फलं दुःखं
ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्ट्वानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च। श्रीपितृगायत्री मंत्र पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात्। पितृदेवतायै नमः। ओम देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्र पंजर कवचम् ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धो पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्
इत्येतत् कवचं दिव्यं सौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयति सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राङ्बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे तर्घशरीरवान् नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरुमे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता काङ्बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति
ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवां तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेष्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदां लोकान् मलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतु ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणान्नतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च श्रीपितृगायत्री मंत्र पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात् पितृदेवतायै नमः। ओम देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्र पंजर कवचम् ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे
शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरिर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु श्रीराहुकवचम् ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राङ्बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे तर्घशरीरवान् नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता काङ्बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः
पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजोरागात्मकं विद्धि तृष्णासंगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनाम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तममविदां लोकान् मलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसंगिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणान्नतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति
उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थ समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च। श्री पितृगायत्री मंत्र। पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात्। पितृदेवतायै नमः। ओम देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्र पंजर कवचम्। ओम अस्य श्री शनैश्वर वज्र पंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धो पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रांबीजं नमः शक्तिः स्वाहा कीलकं राहु कृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे तर्घ शरीरवान्
नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः श्रीकेतुकवचम् ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ
अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमश्चेतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदां लोकान् मलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च श्रीपितृगायत्री मंत्र पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात् पितृदेवतायै नमः ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै नित्यमेव नमो नमः श्री शनि वज्रपंजर कवचम् ओम अस्य श्री शनैश्वर वज्रपंजर कवचस्य कस्य वृषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्यैरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्वरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमोजानुयुगं तथा पादो मन्दगतिः पातु
सर्वांगं पातु पिप्पलः अंगूपांगानि सर्वाणि रक्षेण मे सूर्यनंदनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु श्रीराहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः रांबीजं नमः शक्तिः स्वाहा कीलकं राहु कृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे तर्घशरीरवान् नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता काङ्बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च
मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहि देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तममविदां लोकान् मलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणान्नतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च श्रीपितृगायत्री मंत्र पितृगणाय विद्महे जगद्धारिणी धीमहि
तन्नो पितृ प्रचोदयात्। पितृदेवतायै नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्र पंजर कवचम्। ॐ अस्य श्री शनैश्चर वज्र पंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टम जन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु। श्रीराहुकवचम्। ॐ अस्य श्री राहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राङ्बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहु श्रोत्रे तर्घशरीरवान्। नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम। जिह्वां मे सिंहकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु उरु मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। श्रीकेतुकवचम्। ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कङ्बीजं नमः शक्तिः। केतुरिति कीलकं
केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुतिमे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कूपनः पादुपादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गे विनोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्या द्विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां समः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदुत्तमविदां लोकान् मलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं। रजसस्तु फलं दुःखं ज्ञानं तमसः फलं। सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा। जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा। नान्यं गुणेभ्यः कर्तारं
यदा दृष्टानुपश्यति गुणेभ्यः परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् तीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणान् नेतान् तीतो भवति प्रभु किमाचारः कथं चैतां स्त्रीगुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्टास्मकाञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपुक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योऽभ्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च। श्रीपितृगायत्री मंत्र पितृगणाय विद्महे जगद्धारिणी धीमहि तन्नो पितृ प्रचोदयात्। पितृदेवतायै नमः। ओम देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः। स्वाहायै स्वधायै नित्यमेव नमो नमः। श्री शनि वज्रपंजर कवचम्। ओम अस्य श्री शनैश्वर वज्रपंजर कवचस्य कस्य ऋषिः अनुष्टुप् छन्दः श्री शनैश्वर देवता श्री शनैश्वर प्रीत्यर्थे जपे विनियोगः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरिरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्वर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्वरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः स्कन्धो पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु शितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमोजानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गुपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयोऽस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभु। श्री राहु कवचम्। ओम अस्य श्री राहु कवच स्तोत्र मंत्रस्य
चंद्रमा ऋषिः अनुष्टुप् छन्दः रांग बीजं नमः शक्तिः स्वाहा कीलकं राहु कृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहु श्रोत्रे तर्घ शरीरवान् नासिकां मे धूम्रवर्णः शूलपार्णिर्मुखं मम जिह्वां मे सिंहकासूनुः कंठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु उरु मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो ग्रहपति पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। श्रीकेतुकवचम् ॐ अस्य श्री केतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृत पीडा निवारणार्थे सर्वरोग निवारणार्थे सर्वशत्रु विनाशनार्थे सर्वकार्य सिद्ध्यर्थे केतु प्रसाद सिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमुद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कंठं च मे केतुः स्कन्धो पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रह सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षु जानुनीमेति कूपनः पादु पादौ च मे क्रूरः सर्वांगं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणात् विजयी भवेत्।